नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। गतदिने अस्माभिः इकोयणचि इति सूत्रं तदंगतया तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं संयोगान्तस्य लोपः इति सूत्रं अलोन्त्यस्य इति सूत्रं सर्वं अवलोकितं मया सम्यक् पाठितम् इति विश्वासः मम वर्तते। भवद्भिः सम्यक् अधीतम् इति कृत्वा इदानीम् अग्रे गम्यते। इकोयणचि इति सूत्रस्य उदाहरणानि यथा शुद्ध्युपास्यः मध्वरिः धात्रंशः लाकृतिः इति तत्र सुधूयु उपास्यः सुधूयु उपास्यः रूपद्वयं भवति अनचि च इति द्वित्वं भवति चेत् सुदुधूयु उपास्यः इति एकं रूपम् अनच् चैत्यनेन द्वित्वं न भवति चेत् सुधूयु उपास्यः इति एकं रूपम्। उकारस्य उदाहरणं मध्वरिः इति शुद्ध्युपास्यः इति यथा तथैव मधु इति उकारस्य वकारादेशः भवति तत्र अनच् च इति द्वित्वं भवति चेत् मदधुव् अरिः द्वित्वं न भवति चेत् मध्वरिः इति। एवं धात्रंशः धातृ अंशः धातृ इति ऋकारस्य रेफादेशः भवति अनच् च इति द्वित्वं भवति चेत् धातृ अंशः द्वित्वं न भवति चेत् धातृ अंशः मेलने धातृंशः। लृकारस्य उदाहरणं लु आकृतिः लाकृतिः अत्र एकमेव। शुद्ध्युपास्यः मध्वरिः इत्यत्र अयं भेदः अत्र झलां झष् झषि इत्यनेन धकारस्य जष्त्वं धकारः अत्रापि मध्वरिः इत्यत्र धकारस्य जष्त्वं धकारः भवति अत्र तु जलां जशोन्ते इति सूत्रस्य तथा प्रसक्तिः नास्ति झल् नास्ति। अग्रे वयं यान्तावान्तादेशसन्धिविषये पठामः। यान्तावान्तादेशसन्धिः इदानीम् आरभ्यते तर्हि यान्तावान्तादेशसन्धेः कश्चन लघुनियमः कः। पूर्वपदस्य अन्ते एकारः अथवा ओकारः अथवा ऐकारः अथवा औकारः इति भवेत्। परपदस्य आदौ अच् अ इ उ रुल् दृ ए ओ ऐ औ इत्येते वर्णाः भवेयुः। अ इ उ रुल् दृ ए ओ ऐ औ इत्येते वर्णाः भवन्ति चेत् तत्र एकारस्य स्थाने अय् इति आदेशः ओकारस्य स्थाने औ इति आदेशः ऐकारस्य स्थाने आय् इति आदेशः औकारस्य स्थाने आव् इति आदेशः भवति। उदाहरणार्थं पश्यन्तु भवन्तः हरये इति एकारस्य उदाहरणं हरे ए इति वर्तते। अत्र पूर्वपदमस्ति हरे इति परपदमस्ति ए इति अत्र इदानीम् एकारस्य अय् इति आदेशः हर् ए मिलित्वा हरे इति भवति एकारस्य अय् इति आदेशः हर् अय् ए मेलने हरये। उकारस्य उदाहरणं विष्णवे विष्णो ए विष्णो इति पूर्वपदम् ए इति उत्तरपदं विष्णो इति पूर्वपदस्य अन्ते ओकारः वर्तते परपदस्य आदौ अच् एकारः वर्तते अतः ओकारस्य इदानीम् औ इति आदेशः विष्ण औ ए मेलने विष्णवे। ऐकारस्य नायकः इति उदाहरणं नै अकः इति अस्ति इदा न ऐ नै इति न ऐ ऐकारस्य आय् इति आदेशः न आय् अकः नायकः मेलने औकारस्य पावकः पु औ इति अस्ति पु औ इति स्थिते इदानीम् औकारस्य आव् इति आदेशः पु आव् अकः पावकः इति रूपं सिद्ध्यति। एवं कवये भानवे इत्यादि इत्यादि रूपाणि स्वयं द्रष्टव्यानि। एतत् सामान्यनियमः सामान्यतया मया उदाहरणञ्च प्रदर्शितम्। इदानीम् एतदेव पूर्वपदस्य अन्ते एकारः एकारादिः भवेत् परपदस्यादौ अच् भवेत् तथा अस्ति चेत् एकारस्य अयादेशः इत्येतदेव पाणिनीयसूत्रं वक्ति
एचोयवायावः इति यत्सूत्रमः तदस्माकं प्रमाणं संस्कृते पाणिनिसूत्रं प्रमाणम् अतः पाणिनेः यान्तावान्तादेशसन्धिविधायकं पाणिनेः सूत्रमस्ति एचोयवायावः इति अत्र पदच्छेदः एचः अयवायावः इति पदच्छेदः द्विपदं सूत्रं पदार्थोक्तिः एचः इति एच् इति शब्दस्य एच् नाम प्रत्याहारः एच् प्रत्याहारे ए ओ ऐ औ इति एते वर्णाः सन्ति एच् इति प्रत्याहारे चत्वारः वर्णाः सन्ति एचः इति षष्ठीविभक्ति एकवचनम् अयवायावः इति प्रथमाविभक्ति बहुवचनम् अनेन सूत्रेण अयवायावः आदेशाः विधीयन्ते विग्रहः अयवायावः इत्यत्र समासः वर्तते ऐ च औ च आय् च आव् च इति चार्थे द्वन्द्वः इति सूत्रेण इतरेत्रयोगद्वन्द्वसमासः इतरेत्रयोगद्वन्द्वसमासः अस्ति अत्र वाक्ययोजना अनुवृत्तिः सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इको यणचि इति सूत्रात् अचि इति सप्तम्यन्तं पदम् अनुवर्तते अचि इति सप्तमी अतः तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रम् अत्र उपतिष्ठते एचः क्रमात् ऐ औ आय् आव् एते स्युः अचि अचि परे अच् परे अव्यवहितपूर्वे पूर्वपदस्य अन्ते एकारः ओकारः ऐकारः औकारः औकारः भवति चेत् एकारस्य ऐ औ ओकारस्य औ ऐकारस्य आय् औकारस्य आव् इत्येते आदेशाः भवन्ति एच् इत्युक्ते प्रत्याहारः एच् प्रत्याहारे ए ओ ऐ औ इति चत्वारः वर्णाः सन्ति एतेषां क्रमात् उदाहरणम् ए इत्यस्य ऐ इति ओ इत्यस्य औ इति ऐ इत्यस्य आ इति औ इत्यस्य आव् इति आदेशाः भवन्ति ए इत्यस्य ऐ इत्येव कुतः आदेशः ए इत्यस्य औ इति आदेशः भवतु ओ इत्यस्य ऐ इति आदेशः भवतु औ इत्यस्य आय् भवतु ऐ इत्यस्य आव् भवतु आदेशः किमर्थम् एकारस्य ऐ आदेशः औकारस्य आव् इति आदेशः इति चेत् अत्रापि नियमः भवति एकारस्य ऐ एव आदेशः इति तदर्थमपि पाणिनेः सूत्रमस्ति यथासङ्ख्यमनुदेशस्समानाम् इति यथासङ्ख्यम् अनुदेशः समानाम् इति पदच्छेदः त्रिपदं सूत्रं यथासङ्ख्यम् इति अव्ययम् अनुदेशः इति प्रथमाविभक्ति एकवचनं समानाम् इति षष्ठीविभक्ति बहुवचनं मया अत्र एकवचनम् इति लिखितमस्ति बहुवचनम् इति तद्भवेत् षष्ठीविभक्ति बहुवचनं यथासङ्ख्यम् इत्यत्र समासः वर्तते सङ्ख्याम् अनतिक्रम्य इति यथासङ्ख्यं सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यम् अव्ययीभावसमासः एवञ्च यथासङ्ख्यमनुदेशस्समानाम् इति सूत्रस्य अर्थः भवति समसम्बन्धीविधिः यथासङ्ख्यं स्यात् इति इत्युक्ते अत्र चत्वारः सन्ति अत्र चत्वारः सन्ति उद्देश्याः चत्वारः भवन्ति विधेयाः अपि चत्वारः भवन्ति तथा अस्ति चेत् यथासङ्ख्यं भवति आदौ विद्यमानस्य अत्र आदौ विद्यमानस्य समानम् एवं चतुर्धा अत्र उदाहरणं प्रदर्शितम् एकारस्य ऐ ओकारस्य औ ऐकारस्य आय् औकारस्य आव् इति समसम्बन्धीविधिः अत्र पश्यतु ए ओ ऐ औ इति चत्वारः सन्ति एवमेव ऐ औ आय् आव् इति आदेशाः अपि चत्वारः सन्ति एवञ्च समसम्बन्धिविधिः अयं वर्तते अतः समसम्बन्धीयो विधिः तत्र यथासङ्ख्यम् अन्वयः भवति द्वितीय उदाहरणम् अत्र इको यणचि इति सूत्रमपि अस्य सूत्रस्य उदाहरणं भवति ई ऊ रु लृ इति चत्वारः उद्देश्यभूताः सन्ति या वार ल इति चत्वारः विधेयाः सन्ति एवञ्च उद्देश्याः विधेयाः एतयोः समसम्बन्धिः वर्तते अतः अत्र
समसंबंधी अन्वयः यथासंख्यम अन्वयः भवति। एवञ्च यान्तावान्तादेशसन्धिविधायकम् एकं सूत्रं समाप्तम्। इदानीं वान्तादेशविधायकं सूत्रान्तरम् आरभ्यते, वान्तो ये प्रत्यये इति। अत्र पदच्छेदः वान्तः ये प्रत्यये इति पदच्छेदः, त्रिपदं सूत्रं। वान्तः इति प्रथमा विभक्ति एकवचनं, ये इति यु शब्दस्य सप्तमी विभक्ति एकवचनं, प्रत्यये इति प्रत्यय इति शब्दस्य सप्तमी विभक्ति एकवचनं, ये इति सप्तमी विभक्ति एकवचनमस्ति, प्रत्यये इत्यपि सप्तमी विभक्ति एकवचनमस्ति। अतः ये इति प्रत्यये इत्यस्य विशेषणं भवति। विशेषणं भवति चेत् येन विधिस्तदन्तस्य इत्यनेन तदन्तविधिः भवति। अत्र तदन्तविध्यपवादतया यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया तदादिविधिः भवति। नाम यादौ नाम यकारादौ प्रत्यये परे ओदौतोः औ आव् एतौ आदेशौ स्तः इति। अत्र वान्तः इत्यत्र समासः वर्तते। उ अन्ते यस्य सः वान्तः, किम् उ अन्ते यस्य सः वान्तः। वान्तः कुत्र भवति? ऐ औ आय् आव् इत्येतेषु। ऐ इत्यत्र यान्तः अयम्, आय् इत्यपि यान्तः, औ इति वान्तः, औ उ वकारः अन्ते वर्तते, एवम् आव् आव् इति वकारः अन्ते वर्तते, अतः अयं वान्तः। यदि यकारादिप्रत्ययः परे भवति तदानीम् ओकारस्य औ इति आदेशः, औकारस्य आव् इति आदेशः भवति। उदाहरणार्थं यथा गव्यं नाव्यम् इति, गो इति वर्तते, गोः विकारः इति विग्रहे गोपयसोर्यत् इत्यनेन यत् प्रत्ययः गो या इति जातम्। इदानीं गो या इति स्थिते अत्र एचोयवायावः इत्यनेन अवादेशः न भवति। कुतः? एचोयवायावः इति सूत्रेण अवादेशः भवितुं परे उत्तरपदस्य आदौ अच् अपेक्षितम्। अत्र उत्तरपदादौ अच् नास्ति, यकारः वर्तते, यकारः अच् प्रत्याहारे नास्ति, हल् प्रत्याहारे वर्तते। अतः एचोयवायावः इत्यनेन वान्तादेशः न भवति। अतः इदं सूत्रमारब्धं वान्तो ये प्रत्यये इति। अयं यकारादिप्रत्ययः तादृशयकारादिप्रत्यये परे ओकारस्य औ इति आदेशः भवति। यादौ प्रत्यये परे ओकारस्य औ इति आदेशः। अत्र पश्यतु, ग ओ मिलित्वा गो जातः, इदानीम् ओकारस्य औ इति आदेशः, ग औ या, ग औ या मेलने गव्या इति जातम्, गव्यं। पञ्चगव्यम् इति प्रयोगः अस्ति खलु, पञ्चगव्यं, तत्र विद्यमानगव्य इति शब्दम् एवमेव सिद्धमस्ति। एवं नाव्यम् इति, नावातार्यं, नौः इत्युक्ते बोट् इति कथ्यते आङ्ग्लभाषायां, नावातार्यम् इति विग्रहे नौ वयोधर्मविषमूलमूलसितातुलाभ्यस्तातुल्यप्राप्य, नौ वयोधर्मविषमूलमूलसितातुल इत्यादि सूत्रेण यत् इति प्रत्ययः भवति। नौ या इति अस्ति, अयं यत् प्रत्ययः तद्धितः, नौ या इति स्थिते। इदानीम् अत्र एचोयवायावः इत्यनेन वान्तादेशः न भवति। कुतः? परपदस्य आदौ अच् नास्ति, यकारः वर्तते, अतः वान्तो यि प्रत्यये इति सूत्रमारब्धम्। अनेन सूत्रेण औकारस्य आव् इति आदेशः, न आव् या मेलने नाव्या, नाव्यम् इति रूपं सिद्ध्यति। बौद्भिः प्रतिदिनम् एतद् अध्ययनं कर्तव्यं, न्यूनातिन्यूनं त्रिवारं चतुर्वारम् एतत् श्रोतव्यं, पुनः पुनः गतकक्षाः श्रोतव्याः, गतपाठाः पुनः पुनः चिन्तनीयाः, अन्यथा
एतत् नाम तिष्ठति क्षणादूर्ध्वम् अतार्किकः मासादूर्ध्वम् अवैयाकरणः इति वर्तते. एकमासं यावत् भवन्तः एतत् न पठन्ति चेत् सर्वं नूतनतया श्रुतमिव भवति. अतः प्रतिदिनं चिन्तनं कर्तव्यं, नोट्स् कर्तव्यम्, एकत्र लेखनीयं. मया यथा पाठ्यते तथैव भवद्भिरपि पाठनीयम्. अनेन सूत्रेण किं विधीयते, अस्य सूत्रस्य कः अर्थः, अस्य सूत्रस्य उदाहरणं किम् इति सर्वमपि सम्यक् चिन्तनीयं पुनः पुनः. तदानीं शास्त्रं रक्षितं भवति, अस्माकं मम परिश्रमस्य साफल्यं लभ्यते. भवतां कृते पाठनार्थम् अत्र बहुश्रमः अस्माभिः क्रियमाणः वर्तते. बहुश्रमं कृत्वा भवद्भिः पाठ्यते. भवन्तः अस्य उपयोगं न स्वीकुर्वन्ति चेत् महते हानिः, महती हानिः भवति. अतः प्रतिदिनं पठनीयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्.